श्रीकूरनारायणमुनिभिरनुगृहीतं श्रीसुदर्शनशतकम् श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवम् यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम् रङ्गेशविज्ञप्तिकरामयस्य चकारचक्रेशनुतिं निवृत्तये समाश्रयेऽहं वरपूरणीं यः तं कूरनारायणनामकं मुनिम् सौदर्शन्युज्जिगानादिशि विदिशि तिरस्कृत्य सावित्रमर्चिः बाह्याबाह्यान्धकारक्षदजगदगतङ्कारभूम्ना स्वधाम्ना दोःखर्जद्दूरगर्जद्विबुधरिबुवधूकण्ठवैकल्यकल्या ज्वालाजाज्वल्यमाना वितरतु भवतां वीप्सया भीप्सितानि प्रत्युद्यातं मयूखैर्नभसि दिनकृतः प्राप्तसेवं प्रभाभिः भूमौ सौमेरवीभिर्दिवि वरिवसितं दीप्तिभिर्देवधाम्नाम् भूयस्यैभूतयेव स्फुरतु सकलदिग्भ्रान्तसान्द्रस्फुलिङ्गम् चाग्रं जाग्रत्प्रतापं त्रिभुवनविजयव्यग्रमुग्रं महस्तत् पूर्णे पूरैः सुधानां सुमहति लसतः सोमबिम्बालवाले बाहाशाखावरुद्धक्षितिगगनदिवश्चक्रराजद्रुमस्य ज्योतिश्छद्मा प्रवालः प्रकटितसुमनः सम्पदुत्तं सलक्ष्मीं पुष्णन्नाशामुखेषु प्रदिशतु भवतां सप्रकर्षं प्रहर्षम् आरादारात् सहस्राद्विसरति विमतक्षेपदक्षाद्यदक्षात् नाभेर्भास्वत्स्वनाभेर्निजविभवपरिच्छिन्नभूमेश्च नेमेः आम्नायैरेककण्ठैस्तुतमहिममहो माधवीयस्य हेतेः तद्वोद्विक्ष्वेधमानं चतुर्षु चतुरः पुष्यतात् पूरुषार्थान् श्यामं धाम प्रसृत्या क्वचन भगवतः क्वापि बभ्रुप्रकृत्या शुभ्रं शेषस्य भासा क्वचन मणिरुचा क्वापि तस्यैव रक्तम् नीलं श्रीनेत्रकान्त्या क्वचिदपि मिथुनस्यादिमस्येव चित्रां व्यातन्वानं वितानः श्रियमुपचिनुताच्छर्मवश्चक्रभानम् शंसन्त्युन्मेषमुच्छोषितपरमहसो भास्वतः कैटभारेः इंधे सन्ध्येवनक्तञ्चरविलयकरीया जगद्वन्दनीया बन्धूकच्छाज बन्धुच्च विघटितघनच्छेदमेधस्विनी सा राथाङ्गी रश्मिभङ्गी प्रणुततु भवतां प्रत्यगोत्सानमेनः साम्यं धूम्या प्रवृद्ध्या प्रकटयति नभस्तारकाजालकानि स्फौलिङ्गीं यान्ति कान्तिं दिशति यदुदये मेरुरङ्गारशङ्काम् अग्निर्मग्नार्चिरैक्यं भजति दिननिशावल्लभौ दुर्लभाभौ ज्वालावर्ता विवस्तः प्रहरणपतिजं धामवस्तद्धिनोतु दृष्टेधिव्योमचक्रे विकच नवजपासन्निकाशे सकाशम् स्वर्भानुर्भानुरेष स्फुटमिति कलयन्नागतो वेगतोऽस्य निष्टप्तो यैर्निवृत्तो विधुमिव सगसा स्प्रष्टुमद्यापि नेष्टे घर्मांशुं ते घटन्तामहितविहतये भानवो भास्वरावः देवं हेमाद्रितुङ्गं पृथुभुजशिखरं बिभ्रतीं मध्यदेशे नाभिद्वीपाभिरामामरविपिनवतीं शेषशीर्षासनस्थाम्
नेमिं पर्याय भूमिं दिनकरकिरणादिष्टसीमः परीत्य प्रीत्यैवश्चक्रवालाचल इव विलसन्नस्तु दिव्यास्त्ररश्मिः एकं लोकस्य चक्षुद्विविधमपनुदत्कर्मणं रत्रिनेत्रम् दात्रर्थानां चतुर्णां गमयदरिगणं पञ्चतां षड्गुणाढ्यम् सप्तार्चिशोषिताष्टापदनवकिरणश्रेणिरज्यद्दशांशम् पर्यस्याद्वश्यदाङ्गावयवपरिबृढज्योतिरीति सहस्रम् उच्छण्डे यच्छिखण्डे निपीडयति नभक्रोडमर्कोडतिद्याम् अभ्यस्य प्रौढतापक्लपितवपुरपो बिभ्रतीरभ्रपङ्क्तिः धत्ते शुष्यत्सुधोत्सो विधुरपमधुनः क्षौत्रकोशस्य साम्यम् रक्षन्त्वस्त्रप्रभोस्ते रचितसुचरितव्युष्टयो घृष्टयो वहाम् पद्मौघो दीर्घिकाम्भस्य वनिधरतटे गैरिकाम्बुप्रपातः सिन्दूरं कुञ्जराणां दिशि दिशि गगने सान्ध्यमेघप्रबन्धः पारावारे प्रवालो वनभुवि च तथा प्रेक्ष्यमानप्रमुग्धैः सादिष्टं वः प्रबोधं जनयतु धनुजद्वेषिणत्वैषराशिः भानो भानोत्वदीया स्फुरति कुमुदिनी मित्रते कुत्र तेजः तारास्तारादधीरोऽस्य नलन भवतः स्वैरमैरं मतार्चिः शंसन्तीत्थं नभस्ता यदुदयसमये चक्रराजांशवस्ते युष्माकं प्रौढतापप्रभव भवगदापक्रमायक्रमन्ताम् जग्ध्वा कर्णेषु दूर्वाङ्कुरमरिसुदृशामक्षिषु स्वर्वधूनाम् पीत्वा चाम्बश्चरन्त्यः सवृशमनुगता वल्लवेनादिमेन गावो वश्चक्रभर्तुः परममृतरसं प्रश्रितानां दुहानाः ऋद्धिं स्वालोकलुप्तत्रिभुवनतमसः सानुबन्धां तदन्ताम् सेनां सेनां मघो नो महति रणमुखे लम्भयं लम्भयन्ती उत्सेकोष्णालुदोष्णां प्रथमदिविशतामावलीर्यावलीढे विश्वं विश्वम्बराद्यं रथपदधिपतेर्लीलया पालयन्ती वृद्धिः साधीदितीनां वृजिनमनुजनुर्मार्जयित्वार्जितं वः तप्ता स्वेनोष्मणेव प्रतिभटवपुषामस्त्रधाराधयन्ती प्राप्ते वक्षीपभावं प्रतिदिशमसकृत्तन्वती घूर्णितानि वंशास्तिस्फोटशब्दं प्रकटयति पटून्यावहन्त्यट्टहासान् भासावस्यन्दनाङ्गप्रभुसमुदयिनी स्पन्दतां चिन्दिताय देवैरासेव्यमानो दनुजभटभुजादण्डदर्पोष्मतप्तैः आशारोधोतिलङ्घीलुटतुटुपटली लक्ष्यडिण्डीरपिण्डः रिङ्गज्वालातरङ्गत्रुडितरिपुतरुव्रातपातोऽग्रमार्गः चाक्रोवः शोचिरोघः शमयतु दुरितापह्नवं दाववह्निम् भ्राम्यन्ती संश्रितानां भ्रमशमनकरी छन्नसूर्यप्रकाशा सूर्यालोकानुरूपा रिपुहृतयतमस्कारिणी निस्तमस्का धारासम्पातिनी च प्रकटितदहनादीप्तिरस्ते शितुर्वः चित्रा भद्राय विद्रावितविमतजना जायता मायताय निन्येवन्येव काशीदवशिखि जटिलज्योतिषायेन दाहम् कृत्यावृत्या विरिल्ये शलभसुलभया यत्र चित्रप्रभावे
रुद्रोऽभ्यर्त्रेर्दुहित्रा सह गहनगुहां यद्भयादभ्ययासीत् विश्याद्विश्वार्चितो वस्य शुभमनिभृतं शौरिहेति प्रतापः उद्यन् बिम्बादुदारान्नयनजलहिमं मार्जयन् निर्जरीणाम् अज्ञानध्वान्तमूर्च्छाकरजनिरजनी भञ्जनव्यञ्जिताध्वा न्यक्कुर्वाणो ग्रहाणां स्फुरणमपहरन्नर्चिषः पावकीयाः चाक्रे शार्कप्रकाशो दिशतु दश दिशो व्यश्नुवानं यशो वः वर्गस्य स्वर्गधाम्नामपि तनुजनुषां विग्रहं निग्रहीतुं दातुं सद्यो बलानां श्रियमतिशैनीं पत्रभङ्गानुवृत्त्या योक्तुं देदीप्यते यायुगपदपि पुरोभूतिमय्या प्रकृत्या सावोनुद्यादविद्यां द्युतिरमृतरसस्यन्दिनी स्यान्दनाङ्गी दाहं दागं सपत्नान् समरभुविलसद्भस्मनावर्त्मनायान् क्रव्यादप्रेतभूताद्यभिलषितपुषा प्रीतकापालिकेन कङ्कालैः कालधौतं गिरिमिव कुरुते यस्वकीर्तेर्विहर्तुम् घृष्टिः सान्दृष्टिकं वः सकलमुपनयत्वायुधाग्रेसरस्य दग्धानां दानवानां सभसितनिचयैरस्तिभिर्सर्वशुभ्रां पृथ्वीं कृत्वापि भूयो नवरुधिरझरी कौतुकं कौनपेभ्यः कुर्वाणं बाष्पपूरैः कुचतटघृणक्षालनैस्तद्वधूनां पापं पापच्यमानं शमयतु भवतां शस्त्रराजस्य तेजः मागान्मोषं ललाटानलयिति मदनद्वेषिणा ध्यायतेव स्रष्टा प्रोन्निद्रावसाम्बुजदलपटलप्लोषमुत्पश्यतेव वज्राग्निर्मास्मनाशं व्रजदिति चकितेनेव शक्रेण बद्धैः स्तोत्रैरस्त्रेश्वरस्य द्युतुदुरितशतं द्योतमानाद्युतिर्वः शस्त्रास्त्रं शात्रवाणां शलभकुलमिव ज्वालया लेलिहाना घोषैः स्वैः क्षोभयन्ती विघटितभगवद्योगनिद्रान् समुद्रान् व्यूढोरः प्रौढचारत्रुडितपटुरटत्कीकसक्षुण्णदैत्या नेमिः सौदर्शिनीव श्रियमतिशैनीं दाशदादाशताब्दम् धाराचक्रस्य तारागणकणविततिद्योदिदुद्युत्प्रचारा पारावाराम्बुपूरक्वचनपिशुनितोत्तालपातालयात्रा गोत्रात्रिस्फोटशब्दप्रकटितवसुधामण्डली चण्डयाडा पन्थानं वप्रतिश्यात् प्रशमनकुशला पाप्मनामात्मनीनम् यात्रा यात्रातलोका प्रकटितवरुणत्रा समुद्रे समुद्रे सत्त्वा सत्त्वा सहोष्मा कृतसगरुदः स्पन्ददाना ददाना हानिं हानिन्दितानां जगदि परिषतां दानवीनां नवीनां चक्रे चक्रे शनेमिः समुपहरतु सा सप्रभावप्रभावः यत्रामित्रान्दिधक्षौ प्रविशति बलिनो धामनि सीमधाम्नि ग्रस्तापस्तापशीर्णैः प्रगुणितसिगतो मौक्तिकैः शौक्तिकेजैः राशिर्वारामपारां प्रकटयति पुनर्वैरिदाराश्रुपूरैः वृद्धिं निर्याति निर्यापयति स दुरितान्यस्त्रराजप्रधिर्वः कक्ष्यातौल्येन कद्रूतनयफणमणीन् कल्यदीपस्य युञ्जन् पातालान्तः प्रपाती निखिलमपि तमस्वेन धाम्ना निगीर्य दैतेयप्रेयसीनां वमति हृदि हतप्रेयसां भूयसा यः चक्राग्रीजाग्र
क्षुद्रदेशो दहतु विलसितं बह्वसावं हसां वः कृष्णाम्भोदस्य भूषाकृतनयननयव्याहतिर्भार्गवस्य प्राप्तामावेदयन्ती प्रतिभटसुदृशामुद्भटां बाष्पवृष्टिम् निष्टप्ताष्टापतश्रीसममरचमूगर्जितैरुज्जिहाना कीर्तिं वः केतकीभिः प्रथयतु सदृशीं चञ्चला चक्रधारा वप्राणां भेतनीं यः परिणतिमखिलश्लाघनीयां दधानः क्षुण्णां नक्षत्रमालां दिशि दिशि विकिरन् विद्युतातुल्यकक्ष्यः निर्यानेनोत्कटेन प्रकटयति नवं दानवारि प्रकर्षम् चक्राधीशस्य भद्रो वशयतु भवतां सप्रधिश्चित्तवृत्तिम् नाकौकशत्रुजत्रुत्रुटनविघटितस्कन्धनीरन्ध्रनिर्यत् नव्यक्रव्यास्त्रगव्याग्रसनरसलसज्ज्वालजिह्वालवह्निम् यं दृष्ट्वा संयुगीनं पुनरपि विदधध्याशिषो वीर्यवृद्ध्यै गीर्वाणानिर्वृणाना वितरतु स जयं विष्णुहेति प्रधिर्वः धन्वाध्वन्यस्य धारा सलिलमिव धनं दुर्गतस्येव दृष्टिः जात्यन्धस्येव पङ्गोः पतविहृतिरिव प्रीणनी प्रेमभाजाम् पत्युर्मायाः क्रियायां प्रकटपरिणतिर्विश्वरक्षाक्षमायाम् मायामायाविनीं वस्त्रुटयतु महती नेमिरस्त्रेश्वरस्य त्राणं याविष्टपानां वितरति च यया कल्प्यते कामपूर्तिः न स्थातुं यत्पुरस्तात् प्रभवति कलयाप्योषधीनामधीशः उन्मेषो याति यस्या न समयनियतिं साश्रियं वः प्रदेयात् न्यकृत्य द्योतमानात् त्रिपुरहरदृशं नेमिरस्त्रेश्वरस्य नक्षत्रक्षोतभूतिप्रकरविकिरणश्वेतिताशावकाशा जीर्णैः पर्णैरिवद्यां जलधरपटलैश्चूर्णितैरूर्णवहना आजावाजानवाजानतरिपुजनतारण्यमावर्तमाना नेमिर्वात्येव चाक्री प्रणुततु भवतां संहतं पापतूलम् क्षिप्त्वा नेपथ्यशाटीमिव जलदगडां विष्णुकोदण्डचित्रां तारापुञ्जं प्रसूनाञ्जलिमिव विपुले व्योमरङ्गे विकीर्य निर्वेदग्लानि चिन्ता प्रभृति परवशानन्तरादानवेन्द्रान् नृत्यन्नानालयाढ्यं नटैव तनुतां शर्मचक्रप्रधिर्वः दौर्गत्यप्रौढतापप्रतिभटविभवा वित्तधारा सृजन्ती गर्जन्ती चीत्क्रियाभिर्ज्वलदलनशिकोद्गामसौदामिनीका अव्यात्क्रव्याद्वधूढी नयनजलभरैर्दिक्षु नव्याननाव्यान् पुष्यन्ती सिन्धुपूरान् रथचरणपतेर्नेमिकादम्बिनीवः सन्दोहं दानवानामजसमजमिवालभ्यजाज्वल्यमाने वह्नावह्नाय जुक्वत्रिदश परिषदे स्वस्वभागप्रदायी स्तोत्रैर्ब्रह्मादिगीतैर्मुखरपरिसरं श्लाघ्यशस्त्रप्रयोगम् प्राप्तः सङ्ग्रामसत्रं प्रधिरसुररिपोः प्रार्थितं प्रस्नुतां वः उत्पातालातकल्पाण्यसुरपरिषतामावह प्रार्थिनीनाम् अध्वानध्वावबोधक्षपणचनतमः क्षेपतीपोपमानी त्रैलोक्यागारभारोद्वहनसहमनिस्तम्भसम्पत्सकानि त्रायन्तामन्तिमायां विपति सपति वोराणि सौदर्शनानि ज्वालाजालप्रवालस्तपकितशिरसो नाभिमावालयन्त्यः सिक्तारक्ताम्बुपूरैः सकलितवपुषां शात्रवानीकिनीनां
चक्राक्रीडप्ररूढाः भुजगशयभुजो भग्ननिघ्नप्रचाराः पुष्यन्तः कीर्तिपुष्पाण्यरकनकलताः प्रीतयेवः प्रथन्ताम् ज्वालाजालाब्धिमुद्रं क्षितिवलयमिवा बिभ्रती देवि चक्रम् नागेन्द्रस्येव नाभेः पणपरिषदिव प्रौढरत्नप्रकाशा दत्ताम्बोदिव्यहेतेर्मतिमरविततिः ख्यातसाहस्रसङ्ख्या सङ्ख्यावत्सङ्घचित्तश्रवणहरगुणस्यन्धि सन्दर्भगर्भाम् ब्रह्मेशोपक्रमाणां बहुविधविमतक्षोदसम्मोदितानां सेवायै देवतानां दनुजकुलरिपोः पिण्डिकात्यङ्गभाजाम् तत्तद्वामान्तसीमा विभजन विधये मानदण्डायमाना भूमानं भूयसावो दिशतु दशशती भास्वरानामराणाम् ज्वालाकल्लोलमालानिपिटपरिसरां नेमि वेलां दधाने पूर्वेणाक्रान्तमध्ये भुवनमयः विर्भोजिना पूरुषेण प्रस्फूर्जत्प्राज्यरत्ने रथपतजलधा वेधमानैः स्फुलिङ्गैः भद्रं वो विद्रुमाणां श्रियमरविततिर्विस्तृणाना विधत्ताम् नासीरस्वैरभग्नप्रतिभटरुधिरासारधारावसेकान् एकान्तस्मेरपद्मप्रकरसहचरच्छायया प्राप्य नाभ्या मुक्तानीवाङ्कुराणि स्फुरदनलशिखादर्शितप्राक्प्रवालानि अव्याघातेन भव्यं प्रददतु भवतां दिव्यहेते तरहणी दावोल्कामण्डलीवद्रुमगणगहने बाडवस्येव वह्नेः ज्वालावृद्धिर्महाब्धौ प्रवयसि तमसि प्रातरत्कप्रभेव चक्रे जादानवानां हयकरटिघटा सङ्कटे जाघटीति प्राज्यं सावः प्रदेयात्पदमरपरिषत् पद्मनाभायुधस्य तापाद्दैत्यप्रतापातपसमुचितात्रायमानं त्रिलोकीं लोलैर्ज्वालाकलापैः प्रकटतभितश्चीनपट्टाञ्चलानि छत्राकारं शलाका इव कनककृता शौरिदोर्दण्डलग्नम् भूयासुर्भूषयन्त्यो रथचरणमरस्फूर्तयः कीर्तयेवः नाभीशालानिखातां नहनसमुचितां वैरिलक्ष्मीवशानां सम्यद्वारीहृतानां समनुविदधि काञ्चनालानपङ्क्तिम् राज्या च प्राज्यदैत्यव्रजविजयमहोत्तम्भितानां भुजानां तुल्या चक्रारमाला तुलयतु भवतां तूलवच्छत्रुलोकम् आदेवेश्चक्रवालात्तिशैव वितताः पिण्डिका चण्डदीप्तेः दीप्तादीपा इवाराद्गगनरणतमीगाहिनः पूरुषस्य शाणेरोषाणितानां रथचरणमये शत्रुशौण्डीर्यहेम्नां रेखाः प्रत्यग्रलग्ना इव भुवनमरश्रेणयः प्रीणयन्तु दीप्तैरर्चिः प्ररोगैर्दलवति विधृते बाहुनालेन विष्णोः उद्यत्प्रद्योतनाभं प्रथयति पुरुषं कर्णिकावर्णिकायाम् चूडारं वेदमौलिं कलयति कमले चक्रनाम्नोपलक्ष्ये लक्ष्मीं स्फारामराणि प्रतिविधतु वः केशरश्रीकराणि धातुस्यन्दैरमन्दैः कलुषितवपुषो निर्जराम्भः प्रपहतान् अर्चिष्मत्या स्वमूर्त्या रथचरणगिरेर्नेमिनाभीतटस्य
व्याकुर्वाणारपङ्क्तिर्वितरतु विभुता विस्तृतिं वित्तकोटी कोटिरच्छत्रपीठी कटककरिकढा चामरस्रग्निं वहा ऐक्येन द्वादशानामशिशिरमहसां दर्शयन्ती विवृत्तिं दत्तस्वर्लोकलक्ष्म्यास्तिलक इव मुखे पद्मरागद्रवेण देजाद्दैतेयदर्पक्षितिकरणरणप्रेणितां भोजनाभिः नाभिर्नाभित्वमुर्व्यासुरपतिविभवस्पर्शि सौदर्शिनी वहा शस्त्रस्यामे शताङ्गक्षितिभृतितरलैरुत्तरङ्गे तुरङ्गैः त्वङ्गन्मातङ्कनक्रे कुपितभटमुखच्छायमुग्धप्रवाले अस्तोकं प्रस्नुवाना प्रतिभटजलधौ पाटवं बाटवस्य श्रेयो वः संविधत्तां श्रितदुरितहरा श्रीधरास्त्रस्य नाभिः ज्वालाचूडालकालानलचलनसमाडम्बरा साम्परायम् या सा वासाद्यमाद्यत्सुरसुभडभुजा स्फोटकोलाहलाढ्यम् दैत्यारण्यं दहन्ती विरचयति यशोभूतिशुभ्रां धरिद्रीं सा वश्चक्रस्य नक्रस्य दमृतिदगजत्रायिणी नाभिरव्यात् विन्दन्ती सान्ध्यमर्चिर्विदलितवपुषः प्रत्यनीकस्य रक्तैः स्फायन्नक्षत्रराशिर्दिशि दिशि कणशः कीकसैः कीर्यमाणैः नाकौकः पक्ष्मलाक्षी नवमदहसि तच्छायया चन्द्रपादान् राचाङ्गी विस्तृणाना रचयतु कुशलं पिण्डिकायाविनीवः निस्सीमं निःसृताया भुजधरणिधरा घाटतः कैटभारेः आशाकूलङ्कशर्धेरहितबलमहाम्बोधिमासादयन्त्या चक्रज्वालापगायाश्चलदरलहरी मालिकादन्तुरायाः बिभ्रत्यावर्तभावं भ्रमयतु भुवने पिण्डिकावः प्रशस्तिम् पाणौ कृत्वा हवाग्रे प्रतिभटविजयोपार्जितां वीरलक्ष्मीम् आनीतायास्ततोऽस्याश्वसविधमसुरद्वेषिणा पूरुषेण प्रासादं वासहेतो विरचितमरुणैरश्मिभिः सूचयन्ती नाभिर्वो निर्मिमीतां रथचरणपतेर्निर्वृतिं निर्विघाताम् दिण्डीरापाण्डुगण्डैररियुवति मुखैः पिण्डिका कृष्णहेते उच्चण्डाश्रुप्रवर्षैरुपरततिलकैरुक्तशौण्डीर्यचर्या द्वित्रग्रामाधिपत्यद्रुहिणमदमशी दूषिताक्षक्षमाभृत् सेवा हेमाकपाकं शमयतु भवतां कर्म शर्म प्रतीपम् पर्याप्तामुन्नतिं या प्रथयति कमलं यातिरो भाव्यभाति स्रष्टुसृष्टेर्दवीयः कुवलयमहितं या बिभर्ति स्वरूपम् भूम्ना स्वेनान्तरिक्षं कबलयति च या सा विचित्रा विधत्ताम् दैतेजारातिनाभिर्द्रविणपतिपतद्वेषिणीं सम्पदं वहा वाणी वाङ्गैश्चतुर्भिः सतसि सुमनसां द्योतमानस्वरूपा बाह्वन्तस्तामुरारेरभिमतमखिलं श्रीरिव स्पर्शयन्ती दुर्गे वोग्राकृतिर्या त्रिभुवनजननस्थेम संहारधुर्या मर्यादालङ्घनं वः क्षपयतु महती हेतिवर्यस्य नाभिः स्रग्भिः सन्तानजाभिर्मधुरमधुरसस्यन्दसन्दोगिनीभिः पाटीरैः प्रौढचन्द्रातपचयसुषमालोपनैर्लेपनैश्च धूपैः कालागरूणामपि सुरसुदृशो विस्रमर्चासु यस्याः
गन्धं रुन्धन्ति सावश्चिरमसुरभितो नाभिरव्यादभव्यात् अम्हः संहत्य दग्ध्वा प्रतिजनिजनितं प्रौढसंसारवन्या दूराध्वन्यानधन्यान् महति विनितिभिर्वामनि स्थापयन्ति विश्रान्तिं शाश्वतीं या नयति रमयतां चक्रराजस्य नाभिः सम्यन्मोमुह्यमानत्रिदशरिपुदशा साक्षिणी वः श्रुत्वा यन्नाम शब्दं श्रुतिपथकटुकं देवनक्रीडनेषु स्वैर्वैरिस्वैरवत्यो भयविवशधियः कातरन्यस्तशाराः मन्दाक्षं यान्त्यमन्तं प्रति युवतिमुखैर्दर्शितोत्प्रासदर्पैः अक्षं सौदर्शनं तत्क्षपयतु भवता मेधमानां धनायाम् व्यस्तस्कन्धं विशीर्णप्रसवपरिकरं प्रत्तपत्रोपमर्दम् सम्यद्वर्षासु तर्षातुरखगपरिषत्पीतरक्तोदकासु अक्षं रक्षस्तरूणामशनिवदशनैरापतन्मूर्ध्नि स्तातस्राधीशितुर्वस्तपकितयशसो द्वेषिणां प्लोषणाय दीक्षां सङ्ग्रामसत्रे महति कृतवतो दीप्तिभिः संहताभिः जिह्वाले सप्तजिह्वे तनुजकुलहविर्जुह्वतो नेमिजुह्वा वैकुण्ठास्त्रस्य कुण्डं महतिव विलसत्पिण्डिका वेदि मध्ये दिश्याद्दिव्यर्द्विदेश्यं पदमिह भवतामक्षतोन्मेषमक्षम् तुङ्गाद्दोरद्रिशृङ्गात्तनुजविजयिनस्पष्टदानोद्यमहनाम् शत्रुस्तम्भे रमाणां शिरसि निपततस्त्रस्तमुक्तास्ति पुञ्जे रक्तैरभ्यक्तपूर्तेर्विदलनगलितैर्व्यक्तवीरायितर्धेः हरियक्षस्यारिभङ्गं जनयतु जगतामीडितं क्रीडितं वः उन्मीलत्पद्मरागं कटकमिव धृतं बाहुना यन्मुरारेः दीप्तान् रश्मीं दधानं नयनमिव यदुत्तारकं विष्टपस्य चक्रे शार्कस्य यद्वा परिधिरविददैत्यहत्यामिवद्राक् अक्षेपक्षे पतित्वा परिघटयतु वस्तद्रढिष्टां प्रतिष्ठाम् क्रीडत्प्रोक्रोडदंष्ट्राहति दलितहिरण्याक्षवक्षः कवाट प्रातुर्भूतप्रभूतक्षदज समुदितारुण्यमुद्रं समुद्रम् उन्मीलत्किंशुकाभैरुपहसितमितैरंशुभिः संशयघ्नीम् अक्षं चक्रस्य दत्तामघशतशमनं दाशुषीं शेमुषीं वः पद्मोल्लासप्रदं यज्जनयति जगति मेधमानप्रबोधाम् यस्य छाया समाना लसति परिसरे रोहिणी तारकाग्र्या नानाहेत्युन्नतत्वं प्रकटयति च यत्प्राप्तकृष्णप्रयाणम् त्रेधा भिन्नस्य धाम्नः समुदय इव तत्पातु वश्चाक्रवक्षम् शोचिर्भिः पद्मरागद्रवसमशुषमैः शोभमानावकाशम् प्रत्यग्राशोकरागप्रतिभटवपुषा भूषितं पूरुषेण अन्तःस्वच्छन्तमग्नोत्थितभृगुतनयं क्षत्रियाणां क्षतानाम् आरब्धं शोणितौघैः सरैव भवतो दिव्यहेत्यक्षमव्यात् मत्तानामिन्द्रियाणां कृतविषयमहाकाननक्रीडनानाम् सृष्टं चक्रेश्वरेण ग्रगणदिशनया वारिवद्वारणानाम् गम्भीरं यन्त्रगर्दं कमपि कृतधियो मन्वते यत्प्रदेयात् अस्थूलां संवितं वस्त्रिजगदभिमतस्थूललक्षं तदक्षम्
प्राणादीन् सन्नियम्य प्रणिहितमनसां योगिनाम् अन्तरङ्गे तुङ्गं सङ्कोच्य रूपं विरचितदगराकाशकृच्छ्रासिकेन प्राप्तं यत्पूरुषेण स्वमहिमसदृशं धाम कामप्रदं वः भूयात्तद्भूर्भुवः स्वस्त्रयवरिवसितं पुष्कराक्षायुधाक्षम् विद्वान् विद्ध्रेण धाम्ना चरणनखभुवा भग्नवासस्य मध्ये चक्राध्यक्षस्य बिभ्रत्परिहसितजपा पुष्पकोशान् प्रकाशान् शुभ्रैरभ्रैरदभ्रैः शरदि ततयितो व्योम विभ्राजमानम् प्रातस्तादित्यरोचिस्ततमिव भवतः पातु राथाङ्गमक्षम् श्रीवाणी वाङ्मृडान्यो विददति भजनं शक्तयो यस्य दिक्षु प्रागव्यूहं यदाद्यं प्रथममपि गुणं भारती पाञ्चरात्री घोरां शान्तां च मूर्तिं प्रथयति पुरुषः प्राक्तनः प्रार्थनाभिः भक्तानां यस्य मध्ये दिशतु तदनघामक्षमध्यक्षतां वः रक्षः पक्षेण रक्षत्क्षतममरगणं लक्ष्य वैलक्ष्यमाजौ लक्ष्मीमक्षीयमाणां बलमथनभुजे वज्रशिक्षानपेक्षे निक्षिप्य क्षिप्रमध्यक्षयति जगति यद्दक्षतां दिव्यहेते अक्षामामक्षमां तत्क्षपयतु भवतामक्षजिल्लक्षमक्षम् ज्योतिश्चूडालमौलिस्त्रिनयनवदनः षोडशोत्तुङ्गबाहुः प्रत्यालीढेन तिष्ठन् प्रणवशशधराधारषट्कोणवर्ती निस्सीमेन स्वधाम्ना निखिलमपि जगत्क्षेमवन्निर्मिमाणः भूयात् सौदर्शनो वः प्रतिभटपरुषः पूरुषः पौरुषाय वाणी पौराणिकीयं प्रथयति महितं प्रेक्षणं कैटभारेः शक्तिर्यस्येषु दंष्ट्रानखपरशु मुखव्यापिनी तद्विभूत्याम् कर्तुं यत्तत्त्वबोधो न निशितमतिभिर्नारदाद्यैश्च शक्यः दैवीं वो मानुषीं च क्षिपतु सविपतं दुस्तरामस्त्रराजः रूढस्तारालवाले रुचिरदलचयश्यामलैः शस्त्रजालैः ज्वालाभिः सप्रवालः प्रकटितकुसुमो बद्धसङ्घैः स्फुलिङ्गैः प्राप्तानां पादमूलं प्रकृतिमधुरयाच्छायया तापहृद्वः दत्तामुद्दोः प्रकाण्ठः फलमभिलषितं विष्णुसङ्कल्पवृक्षः धाम्नामैरं मदानां निचयमिव चिरस्थायिनां द्वादशानां मार्ताण्डानां समूढं मह इव बहुलां रत्नभासामि वर्धिम् अर्चिः सङ्घातमेकीकृतमिव शिखिनां बाडवाग्रेसराणां शङ्कन्ते यस्य रूपं स भवतु भवतां तेजसे चक्रराजः उग्रं पश्याक्षमुद्यद्भ्रुकुटिसमुकुटं कुण्डलिस्पष्टदंष्ट्रम् चण्डास्त्रैर्बाहुदण्डैर्लसदनलसमक्षौमलक्ष्योरुकाण्डम् प्रत्यालीढस्तपादं प्रथयतु भवतां पालनव्यग्रमग्रे चक्रे शोकालकालेरितभटविकटाटोपलोपाय रूपम् चक्रं कुन्तं कृपाणं परशुहुतवः वङ्कुशं दण्डशक्ति शङ्खं कोदण्डपाशौ हलमुसलगदा वज्रशूलांश्च हेतीन् दोर्भिः सव्यापसव्यैर्दददुलबलस्तम्भितारादिदर्पैः यूगस्तेजोऽभिमानी नरकविजयिनो जृम्भतां सम्पदेवः
चक्रं कुन्तं कृपाणं परशुहुतवः वङ्कुशं दण्डशक्ती शङ्खं कोदण्डपाशौहलमुसलगता वज्रशूलांश्च हेतीन् दोर्भिः सव्यापसव्यैर्ददतुलबलस्तम्भितारादिदर्पैः व्यूगस्तेजोऽभिमानी नरकविजयिनो जृम्भतां सम्पदेवः पीतं केशेरिपोरप्यसृजिरथपते संश्रितेऽप्युत्कटाक्षम् चन्द्राधः कार्यन्त्रे वपुषि च दलने मण्डले च स्वराङ्कम् हस्ते वक्त्रे च केतिस्तपकितमसमं लोचने मोचने च स्तातस्तोकायधाम्ने सुरवरपरिषत्सेवितं दैवतं वः चित्राकारैः स्वचारैर्मितसकलजगज्जाकरूकप्रतापः मन्त्रं तन्त्रानुरूपं मनसि कलयतो मानयन्नात्मगुह्यान् पञ्चाङ्गस्फूर्तिनिर्वर्तितरिपुविजयो धाम षण्णां गुणानां लक्ष्मीं राजासनस्थो वितरतु भवतां पूरुषश्चक्रवर्ती अक्षावृत्ताभ्रमालान्यरविवरलुठच्छन्द्रचण्डद्युतीनी ज्वालाजालावलीढस्फुरदुदुपटली पाण्डुदिङ्मण्डलहनी चक्रान्ताक्रान्तचक्राचलचलितमहीकचक्रवालार्तशेषाणि अस्त्रग्रामाग्रिमस्य प्रददतु भवतां प्रार्थितं प्रस्थितानि शूलं त्यक्तात्मशीलं सृणिरनुघगृणिः पट्टिसस्पष्टसादः शक्तिशालीनशक्तिकुलिशमकुशलं कुण्ठधारः कुठारः दण्डश्चण्डत्वशून्यो भवति तनुधनुर्यत्पुरस्तात् सवस्तात् ग्रस्ताशेषास्त्रगर्वो रथचरणपतिः कर्मणे शार्मणाय क्षुण्णाजानेयवृन्दं क्षुपितरथगणं सन्नसान्नाह्ययूथम् क्ष्वेलासम्रम्भहेलाकलकलविगळत्पूर्वगीर्वाणगर्वम् कुर्वाणः साम्पराजं रथचरणपतिस्थेयसीं वः प्रशस्तिम् दुग्धां दुग्धाब्धिभासं भयविवशशुनासीरनासीरवर्ती द्रुह्यद्दोशालिमालिप्रहरणरभसोत्तानि ते वैनतेजे विद्रादिद्राक्प्रयुक्तः प्रथनभुवि परावर्तमानेन भर्त्रा निर्जित्य प्रत्यनीकं निरवधिकचरद्धास्तिकाश्वीयरथ्यम् पत्स्यं विश्वस्य दाश्वान् प्रथयति भवतो हेतिरिन्द्रानुजस्य नन्दिन्यानन्दशून्ये गलति गणपतौ व्याकुले बाहुले ये चण्डे चाकित्यकुण्डे प्रमथ परिषति प्राप्तवत्यां प्रमाथम् उच्छिद्याजौ बलिष्ठं बलिजभुजवनं यो ददावादिभिक्षोः भिक्षां तत्प्राणरूपां स भवत कुशलं कृष्णहेतिः क्षिणोतु रक्तौघाभ्यक्तमुक्ता फललुलितललद्वीचिवृद्धौ महाब्धौ सन्ध्यासम्बद्धताराजलधरशबलाकाशनीकाशकान्तौ गम्भीरारम्भमम्बश्चरमसुरकुलं वेदविघ्नं विनिघ्नन् निर्विघ्नं वः प्रसूतां व्यपगतविपतं सम्पतं चक्रराजः काशीविप्लोषचैद्यक्षपणधरणिजध्वंससूर्यापिधान ग्रागद्वेधाद्वमालित्रुटनमुखकथा वस्तु सत्कीर्तिगाथाः गीयन्ते किन्नरीभिः कनकगिरिगुहागेहिनीभिर्यदीयाः देयाद्दैतेयवैरी सकलभुवनश्लाघनीयां श्रियं वहाम् नानावर्णान् विवृण्वन् विरचितभुवनानुग्रहान् विग्रहाण्यः
चक्रेष्वष्टासु मृष्टासुरवरतरुणी कण्ठकस्तूरिकेषु आदारादर्णमालावदिषु वसति यः पूरुषो वस्वदेजात् व्यध्वैरुद्धूतसत्त्वैरुपहितमबहिर्ध्वान्तमध्वान्तवर्ती द्वात्रिंशत्षोडशाष्टप्रभृतिपृथुभुजस्फूर्तिभिर्मूर्तिभेदैः कालाद्ये चक्रषट्के प्रकटितविभवः पञ्चकृत्यानुरूपम् अर्थानामर्चितानामहरहरखिलं निर्विलम्बैर्विलम्बैः कुर्वाणो भक्तवर्गं कुशलिनमवतादायुधग्रामणीर्मः कोणैरर्णैः सरोजैरपि कपिशगुणैः षड्भिरुद्भिन्नशोभे श्रीवाणी पूर्विकाभिर्ददति विलसतः शक्तिभिः केशवादीन् तारान्ते भूपुरादौ रथचरणगता शार्ङ्गखड्गाङ्किताशे यन्त्रे तन्त्रोदिते वस्फुरतु कृतपदं लक्ष्मलक्ष्मीसखस्य दंष्ट्राकान्त्या कटारे कपटकिटितनोः कैटभारे रधस्तात् ऊर्ध्वं हासेन विद्धे नरहरिवपुषो मण्डले वासवीजे प्राक्प्रत्यक्सान्ध्यसान्ध्रच्छविभरभरिते व्योम्नि विद्योतमानः दैतेयोत्पातशंसीरविरिवरहयद्वस्त्रराजोरुजम्बः कोणे क्वापि स्थितोऽपि त्रिभुवनविततश्चन्द्रधामापि रूक्षः रुक्मच्छायोऽपि कृष्णाकृतिरणलमयोऽप्याश्रितत्राणकारी धारासारोऽपि दीप्तो दिनकररुचिरोऽप्युल्लसत्तारकश्रीः चक्रेशश्चित्रभूमा वितरतु विमतत्रासनं शासनं वः शुक्लः शक्रस्तवस्ते सह दहनकलां कालतेजन्नकहलः किं वो रक्षांसि रक्षा तव फलतु पते जादसां पादसेवा वायो हृद्योऽपि भर्तुस्त्यज धनदमदं सेव्यतां त्र्यम्बकेति प्राहुर्यद्यन्त्रपालाः सदनुजविजयी हन्तु तन्त्रालुतां वः गायत्र्यर्नारचक्रे प्रथममनुसखस्मेरपत्रारविन्दे बिम्बं वन्ने स्त्रिकोणं वहति जय जयात्यष्टशक्तौ निषण्णा शोकं वो शोकमूले पतसविधलसद्भीम भीमाक्ष भीमा पुंसो दिव्यास्त्रधामा पुरुषहरिमयी मूर्तिरस्यत्वपूर्वा पाश्चात्याशोकपुष्पप्रकरणिपतितैः प्राप्तरागं परागैः सन्ध्यारोचिः सगन्धैः स्वपतशशधरं प्रेक्ष्यतारानुषक्तम् पद्मानाबद्धकोशानिव सुरनिवहैरञ्चलीन् कल्प्यमानान् चक्राधीशोऽभिनन्दन् प्रतिशतु सदृशीम् उत्तमश्लोकतां वः रक्ताशोकस्य वेदस्य च निहितपदं प्राप्तशाकस्य मूले चक्रैरस्त्रैस्तदाद्यैरपि महितचतुर्भिश्चतुर्बाहुदण्डम् आसीनं भासमानं स्थितमपि भयतस्त्रायतां तत्त्वमेकम् पश्चात्पूर्वत्र भागे स्फुटनरहरितामानुषं जानुषाद्वः प्राणे दत्तप्रयाणे मुषितदिशि दृशि त्यक्तसारे शरीरे मत्यां व्यामोहवत्यां सतमसि मनसि व्याहते व्याहृते च चक्रान्तर्वर्ति मृत्युप्रतिभयमुभयाकारचित्रं पवित्रम् तेजस्तत्तिष्ठतां वस्त्रिदशकुलधनं तीक्ष्णं तीक्ष्णदंष्ट्रम् यस्मिन् विन्यस्य भारं विजयिनि जगतां जङ्गमस्थावराणां
लक्ष्मीनारायणाख्यं मिथुनमनुभवद्युद्युदारान् विहारान् आरोग्यं भूतिमायुः कृतमिह बहुना यद्यदास्थापदं वः तत्तत्सद्यः समस्तं दिशतु स पुरुषो दिव्यहेत्यक्षवर्ती यस्मिन् विन्यस्य भारं विजयिनि जहतां जङ्गमस्थावराणाम् लक्ष्मीनारायणाख्यं मिथुनमनुभवद्युद्युदारान् विहारान् आरोग्यं भूतिमायुः कृतमिह बहुना यद्यदास्थापदं वः तत्तत्सद्यः समस्तं दिशतु स पुरुषो दिव्यहेत्यक्षवर्ती पद्यानां तत्त्वविद्याद्युमणिगिरिशवीथ्यङ्क्यसङ्ख्याधराणाम् अर्चिस्वङ्गेषु नेम्यादिषु च परमतः पुंसि षड्विंशतेश्च सङ्घैः सौदर्शनं यः पठति कृतमितं कूरनारायणेन स्तोत्रं निर्विष्टभोगो भजति स परमां चक्रसायुज्यलक्ष्मीम् पद्यानां तत्त्वविद्याद्युमणिगिरिशवीथ्यङ्क्यसङ्ख्याधराणाम् अर्चिष्वङ्गेषु नेम्यादिषु च परमतः पुंसि षड्विंशतेश्च सङ्घैः सौदर्शनं यः पठति कृतमिदं कूरनारायणेन स्तोत्रं निर्विष्टभोगो भजति स परमां चक्रसायुज्यलक्ष्मीम् श्रीकूरनारायणमुनिविरचित श्रीसुदर्शनशतकं सम्पूर्णम्।